सत्संग में आया कर, गीत शिव की गाया कर। शाम सवेरे बैठ के बंदे ध्यान शिव का लगाया कर। तू सत्संग में आया कर, गीत शिव के गाया कर। शाम सवेरे बैठ के बंदे ध्यान शिव का लगाया कर। नहीं लगता कुछ मोल रे, मिट्टी में ना रोल रे। अब जो मिला है फिर ना मिलेगा, कभी नहीं कभी नहीं कभी नहीं। तू सत्संग में आया कर, गीत शिव के गाया कर। शाम सवेरे बैठ के बंदे ध्यान शिव का लगाया कर। ध्यान शिव का लगाया कर, ध्यान शिव का लगाया कर। जय शिव शंकर जी। शिव शंकर भोलेनाथ, नीलकंठ और अर्धनारीश्वर जैसे कई नामों से जाने जाते हैं। मान्यता है कि जो भी भक्त भोलेनाथ की सच्ची श्रद्धा से आराधना करता है, उसके सब दुख दूर हो जाते हैं। शिव पुराण में यह वर्णन मिलता है कि शिव इस सृष्टि के आरंभ से हैं और इस सृष्टि के अंत होने के बाद भी रहेंगे। शिव ही आदि हैं और शिव ही अनंत हैं। त्रिदेवों में शिव ही परम शक्ति है और जो सब देवताओं के आराध्य हैं। इस सृष्टि में जीवन का संचार करने वाले शिव ही थे, जिन्होंने आदि शक्ति के साथ मिलकर सृष्टि में जीवन संभव बनाया। शिव शंकर को भोलेनाथ भी कहते हैं, क्योंकि शिव शंकर अपने भक्तों की भक्ति से शीघ्र ही प्रसन्न होकर उनको उनका मनवांछित फल देते हैं। इसीलिए तो कहते हैं, कोई नहीं इस दुनिया में तेरे जैसा वरदानी। नित सिमरन करते नाम तेरा संत ऋषि और ज्ञानी। बाबा संत ऋषि और ज्ञानी, ना जाने किस पर खुश होकर तो क्या से क्या दे डाले। शिव शंकर डमरू वाले, तुम हो भोले भाले। शिव शंकर डमरू वाले। शिव का अर्थ होता है जो नहीं है, अर्थात शून्य। इस सृष्टि में सब कुछ शून्यता से आता है और वापस शून्य में ही चला जाता है। सब कुछ शिव से ही आता है और शिव में ही चला जाता है। शिव समस्त ब्रह्मांड है। शिव वह चेतना है जहाँ से सब कुछ आरंभ होता है, जहाँ सबका पोषण होता है और जिसमें सब कुछ विलीन हो जाता है। शिव स्तुति मंत्र में शिव को शुद्ध चेतना कहा गया है। चिदानंद रूप है, शिवोहम शिवोहम। चेतना ही शिव है, शिव ही चेतना है। आइए शिव जी के इस प्रिय मंत्र का आखिर तक हमारे साथ प्रेम पूर्वक जाप करें। शिव शंकर जी कल्याण करें। प्रेम पूर्वक मंत्र जाप शुरू करेंगे। ना पुण्यम ना पापम ना सौख्यम ना दुखम, ना मंत्रो ना तीर्थो ना वेदा ना यज्ञ। चिदानंद रूपा शिवोहम शिवोहम। चिदानंद रूपा शिवोहम शिवोहम। चिदानंद रूपा शिवोहम शिवोहम। चिदानंद रूपा शिवोहम शिवोहम। ना पुण्यम ना पापम ना सौख्यम ना दुखम, ना मंत्रो ना तीर्थो ना वेदा ना यज्ञ। चिदानंद रूपा शिवोहम शिवोहम। चिदानंद रूपा शिवोहम शिवोहम। चिदानंद रूपा शिवोहम शिवोहम। चिदानंद रूपा शिवोहम शिवोहम। ना पुण्यम ना पापम ना सौख्यम ना दुखम, ना मंत्रो ना तीर्थो ना वेदा ना यज्ञ। चिदानंद रूपा शिवोहम शिवोहम। चिदानंद रूपा शिवोहम शिवोहम। चिदानंद रूपा शिवोहम शिवोहम। चिदानंद रूपा शिवोहम शिवोहम।
నా పుణ్యం నా పాపం నా సౌఖ్యం నా దుఃఖం నా మంత్రో నా తీర్థో నా వేద నా యజ్ఞ చిదానంద రూప శివోహం శివోహం చిదానంద రూప శివోహం శివోహం చిదానంద రూప శివోహం శివోహం చిదానంద రూప శివోహం శివోహం నా పుణ్యం నా పాపం నా సౌఖ్యం నా దుఃఖం నా మంత్రో నా తీర్థో నా వేద నా యజ్ఞ చిదానంద రూప శివోహం శివోహం చిదానంద రూప శివోహం శివోహం చిదానంద రూప శివోహం శివోహం చిదానంద రూప శివోహం శివోహం నా పుణ్యం నా పాపం నా సౌఖ్యం నా దుఃఖం నా మంత్రో నా తీర్థో నా వేద నా యజ్ఞ చిదానంద రూప శివోహం శివోహం చిదానంద రూప శివోహం శివోహం చిదానంద రూప శివోహం శివోహం చిదానంద రూప శివోహం శివోహం నా పుణ్యం నా పాపం నా సౌఖ్యం నా దుఃఖం నా మంత్రో నా తీర్థో నా వేద నా యజ్ఞ చిదానంద రూప శివోహం శివోహం చిదానంద రూప శివోహం శివోహం చిదానంద రూప శివోహం శివోహం చిదానంద రూప శివోహం శివోహం నా పుణ్యం నా పాపం నా సౌఖ్యం నా దుఃఖం నా మంత్రో నా తీర్థో నా వేద నా యజ్ఞ చిదానంద రూప శివోహం శివోహం చిదానంద రూప శివోహం శివోహం చిదానంద రూప శివోహం శివోహం చిదానంద రూప శివోహం శివోహం నా పుణ్యం నా పాపం నా సౌఖ్యం నా దుఃఖం నా మంత్రో నా తీర్థో నా వేద నా యజ్ఞ చిదానంద రూప శివోహం శివోహం చిదానంద రూప శివోహం శివోహం చిదానంద రూప శివోహం శివోహం చిదానంద రూప శివోహం శివోహం నా పుణ్యం నా పాపం నా సౌఖ్యం నా దుఃఖం నా మంత్రో నా తీర్థో నా వేద నా యజ్ఞ చిదానంద రూప శివోహం శివోహం చిదానంద రూప శివోహం శివోహం చిదానంద రూప శివోహం శివోహం చిదానంద రూప శివోహం శివోహం నా పుణ్యం నా పాపం నా సౌఖ్యం నా దుఃఖం నా మంత్రో నా తీర్థో నా వేద నా యజ్ఞ చిదానంద రూప శివోహం శివోహం చిదానంద రూప శివోహం శివోహం చిదానంద రూప శివోహం శివోహం చిదానంద రూప శివోహం శివోహం నా పుణ్యం నా పాపం నా సౌఖ్యం నా దుఃఖం నా మంత్రో నా తీర్థో నా వేద నా యజ్ఞ చిదానంద రూప శివోహం శివోహం చిదానంద రూప శివోహం శివోహం చిదానంద రూప శివోహం శివోహం చిదానంద రూప శివోహం శివోహం నా పుణ్యం నా పాపం నా సౌఖ్యం నా దుఃఖం నా మంత్రో నా తీర్థో నా వేద నా యజ్ఞ చిదానంద రూప
शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं
शिवोऽहम् ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहम् ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहम् ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहम् ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहम् ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहम् ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहम् ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहम् ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहम् ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहम् ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ
चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा
सौख्यं न दुःखं न मन्त्रो न तीर्थो न वेदा न यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थो न वेदा न यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थो न वेदा न यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थो न वेदा न यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थो न वेदा न यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थो न वेदा न यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थो न वेदा न यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थो न वेदा न यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थो न वेदा न यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थो न वेदा न यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं
चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं ना पुण्यं ना पापं ना सौख्यं ना दुःखं ना मन्त्रो ना तीर्थो ना वेदा ना यज्ञ चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं चिदानन्दरूपा शिवोऽहं शिवोऽहं
चिदानंद रूपा शिवोऽहं शिवोऽहम्